सूर्यनारायणं वन्दे देवीं त्रिपुरसुन्दरीं गुरुणधिगतार्थांश्च निरन्तरमहं भजे। अर्थवादनिरूपणम्। अर्थवादो विचार्यते। अर्थवादं विचारिकப்படுகிறது। अर्थवादानां तु स्वार्थपरत्वे प्रयोजनाभावात् अध्ययनविधिवशेन फलवदर्थज्ञानार्थत्वस्य आवश्यकत्वात् विधेयगतप्राशस्त्यप्रतिपादनद्वारा विधिवाक्यैकवाक्यतया प्रामाण्यं स चतुर्विधः निंदा प्रशंसा परकृतिपुराकल्पभेदात्नु पोरुदु। अर्थवादवाक्यना என்னன்னு முதல்ல தெரிஞ்சுக்கோங்க. वायव्यग् श्वेतमालभेत भूतिकामहान् एकं विधिवाक्यं भवति। अनन्तरं वायुर्वै क्षेपिष्ठा देवता वायुमेव स्वेन भागधेयेनोपधावति स एवैनं भूतिं गमयति इति अर्थवादवाक्यमपि विधिवाक्येन सह श्रूयते। अस्य वाक्यस्य विधिवाक्यस्य अर्थवादवाक्यस्य च कः अर्थः इति इदानीं चिन्तयामि। इदानीं वदामि। वायव्यं श्वेतम् आलभेत भूतिकामः। भूतिकामः भूतिः नाम ऐश्वर्यम्। ऐश्वर्यकामः स्वर्गकामः यथा ऐश्वर्यकामनावान् वायव्यं श्वेतम् आलभेत। वायव्यं श्वेतं नाम वायुदेवतासम्बन्धि श्वेतं पशुम् आलभेत। तदुपयुज्य यागं कुर्यादिति लक्षणया। अत्र यजि धातुः न श्रूयते, लिङ् प्रत्ययः न श्रूयते चेदपि कथं यागविधायकत्वम् अस्ति, कथं विधिप्रत्ययः लक्षणया स्वीकर्तव्यः इत्यादि अस्माभिः आदौ एव चिन्तितं। सरिया? अतः वायव्यं श्वेतमालभेत भूतिकामः द्रव्यदेवतासम्बन्धेन यागः अनुमीयते। एवं विधिप्रत्ययः अपि अत्र लेट् लकारः वा विधिप्रत्यय लक्षणया परिणामः वा कर्तव्यः एवमस्ति। भवतु। इदानीं यागस्य फलं किं? भूतिः। फलस्य साधनं वायुदेवताकः, वायुदेवताविशिष्टः पशुद्रव्यकः, श्वेतपशुद्रव्यकः यागः लब्धं। विधिवाक्यस्य अयमर्थः। अनन्तरम् अर्थवादवाक्यं भवति। तत्र विधिवाक्ये यत् किञ्चिदस्ति, यद्विधीयते तस्य स्तुतिं करोति। वायुर्वै क्षेपिष्ठा देवता। क्षेपिष्ठा नाम क्षिप्रगामिनी इत्यर्थः। क्षिप्रगामिनी नाम कः अर्थः? वेगेन गच्छति इत्यर्थः। वेगेन क्षिप्रगमनशीला, वेगेन गन्तुं शक्नोति या देवता सा वायुदेवता। अतः वायुः वायुर्वै क्षेपिष्ठा देवता वायुमेव स्वेन भागधेयेन उपधावति। तादृशवायुदेवतां स्वेन भागधेयेन यजमानः तोषयति चेत् सः शीघ्रं फलं प्रयच्छति। वायुदेवता कुतः? वायुदेवता वेगेन गच्छति किल, अतः वेगेन गमनशीला देवता वेगेन फलं प्रयच्छति इति एकः अर्थवादवाक्यम् एकं भवति। अवगतं वा? इदानीम् अर्थवादवाक्येन नूतनं किमपि ज्ञातव्यं नास्ति। नूतनं ज्ञातव्यं नाम अर्थवादवाक्यस्य पदपदार्थं स्वीकृत्य कश्चन बोधः जायते खलु। तस्मिन् बोधे नूतनतया ज्ञातव्यं बहु नास्ति इति चिन्तयामः। पूर्णं वाक्यं स्वीकृत्य सामान्यतः अंशेन स्वीकृत्य उदाहरणं यच्छन्ति। वायुः वेगेन गच्छति इति भवता न ज्ञायते वा? तद्वेदेन वक्तव्यं वा? तर्हि किमर्थं वायुः वेगेन गच्छति एवं रीत्या वेदे वक्तव्यम् इति चेत् तदानीम् उच्यते यद्विधीयते तस्य स्तुतिः क्रियते। विधेयप्राशस्त्यं। प्राशस्त्यं नाम किम्? उयर्व्। यद्विधीयते तद्विधेयं विधेयस्य प्राशस्त्यं बोधयति। किम्? अर्थवादवाक्यम्। अर्थवादवाक्यं किं करोति? यद्विधीयते तस्य स्तुतिं करोति, तस्य प्राशस्त्यं बोधयति। तेन किं प्रयोजनम् इति चेत् यागस्य फलस्य च कर्मणः फलस्य च, यागस्य इत्येव मास्तु, होमादिकमपि भवति, कर्मणः फलस्य च कार्यकारणभावसम्बन्धः ज्ञायते विधिवाक्येनैव। विधिवाक्येन किं ज्ञायते?
कर्मणः फलस्य च कार्यकारणभावः ज्ञायते ज्ञायते वा न वा न ज्ञायते वा किम् एवं पश्यति ज्ञायते खलु स्वर्गकामो यजेत इति अस्ति यागः कर्म स्वर्गः फलम् अनयोः कार्यकारणभावसम्बन्धः अस्ति वा न वा इति खलु वेदः बोधयति किमपि नावगतम् इतिवत् सः सर्वदा मुखं प्रदर्शयति यत् अवगन्तुं योग्यमस्ति तत्रापि हठं करोति न इदं न अहम् अवगतवान् अवगन्तुम् अहं सिद्धः नास्मि इतिवत् प्रदर्शयति किमर्थं तथा मास्तु क्षिप्रगामी देवता मया किम् उक्तं कर्मणः फलस्य साध्यसाधनभावः अवगतश्चेदपि कदाचित् कर्मणि प्रवृत्तिः न जायते कदाचित् प्रवृत्तिर्न जायते एवमस्ति किल सामान्यतः लोकेपि पश्यतु क्षीरपानम् आरोग्यदायकम् इति कश्चन बालकः जानाति वा न वा क्षीरपानेन आरोग्यं लभ्यते इति कश्चन जानाति वा बहवः बालकाः पञ्चवयस्कबालकः कश्चन अवश्यं जानाति तद् अधः यः अस्ति यस्य पञ्चवयः अपि न जातं सः न जानीयात् भवतु सामान्यतः कश्चन पञ्चवयस्कः बालकः क्षीरपानेन पुष्टिर्भवति इति न जानाति वा तथापि क्षीरं पिबति वा न पिबति तस्य रुचिः नागच्छति कार्यकारणभावं जानाति यथा भवन्तः पठनस्य ज्ञानस्य च कार्यकारणभावं जानन्ति तथापि तथा सम्यक् न पठन्ति सर्वदा पठन्ति वा न पठन्ति बहवः क्रीडार्थं गच्छन्ति क्रीडया समयं यापयन्ति दोषः इति न वदामि क्रीडापि अपेक्षिता वदामि क्रीडां समाप्य पठन्ति वा न मोबैल् फ़ोन् पश्यन्ति एवं रीत्या किमपि कुर्वन्ति किल तर्हि कार्यकारणभावे ज्ञातेपि किं न सिद्ध्यति प्रवृत्तिः न जायते तस्मिन् कर्मणि प्रवृत्तिः न जायते इति एतस्याम् अवस्थायां यत् विधीयते किल तत्र रुचिम् उत्पादयितुं किञ्चित् स्तुतिः क्रियते तथा स्तुतिः क्रियते चेत् प्रवृत्तिः जायते उदाहरणार्थं क्षीरपाने कार्यकारणभावं शर्करा न क्षीरपाने पुष्टिं प्रति कारणत्वं वदामि पुष्टिं प्रति कारणत्वं ज्ञातवतः बालकस्य निकटे माता वदति क्षीरपानेन तव बलं धोनिवत् वर्धते इति वदति झटिति सः पिबति धोनिवत् बलं भवति वा कदाचित् भवेत् न भवेदपि सर्वः अपि तादृशः क्षीरं यः पिबति लोके सर्वस्य तत्सदृशं बलम् अस्ति वा इति तुलनां कर्तुं तु वयं न शक्नुमः कुतः न भवेद्यपि कदाचित् तदपेक्षा अधिकमपि बलं भवेत् किन्तु तत्काले तस्य बालकस्य प्रवृत्तिसिद्ध्यर्थं किमपि उक्त्वा प्रवृत्तिः सम्पाद्यते यथा लोके एवमेव वेदेपि ऐश्वर्यस्य अस्य यागस्य च कार्यकारणभावं ज्ञात्वापि आलस्यादिना यजमानः यागे प्रवृत्तिं न करोति चेत् तदानीं रुचिसम्पादनार्थम् अर्थवादवाक्यं भवति यथा अड्वर्टैस्मेण्ट् इति उच्यते खलु तत् स्थाने वयं चिन्तयितुं शक्नुमः इदानीम् आपणिकः बूस्ट् इति पदार्थं कञ्चन विक्रीणीते तस्य किं प्रयोजनम् इत्युक्तौ क्षीरेण मिश्रणं कृत्वा पातुं शक्यते तस्य किञ्चित् बलं भवति यावत् भवति तावदेव भवति किन्तु सः किं करोति तथा उच्यते चेत् न भवान् क्रीणाति भवतः क्रयणे प्रवृत्तिः तेन सम्पादनीया सः तस्य निकटे शाब्दीभावना अस्ति इति चिन्तयतु आपणिकस्य निकटे अथवा बूस्ट् कम्पनी तस्य जनस्य किमस्ति शाब्दीभावना अस्ति अयम् अत्र क्रयणे प्रवर्तताम् इमेव खलु प्रेरणा शाब्दीभावना इति उच्यते तस्याः शाब्दीभावनायाः साध्यं किं भवत्सु अथवा अस्मत्सु आर्थीभावना उत्पत्तिः तत् क्रयणविषयिणी आर्थीभावना
अस्माकं निकटे उत्पादनीया अस्माकं निकटे उत्पन्ना चेत् तस्य शाब्दिभावनायाः फलं सिद्धम् अस्माभिः क्रयणे अस्माभिः प्रवृत्तिः कर्तव्या इति खलु सः इच्छति अयमत्र प्रवर्तताम् इति आचार्यः यथा इच्छति तद्वत् सः कार्यकारणभावमेव वदति चेत् वयं न प्रवर्तामहे कार्यकारणभावं बूस्ट् इत्यस्य तस्य फलस्य च केवलं कार्यकारणभावं वर्तते चेत् वदति चेत् वयं न प्रवर्तामहे अतः सः धोनी वा टेण्डुल्कर् विराट् कोहली अस्माकं काले टेण्डुल्कर् आसीत् इदानीं कोहली अस्ति इति चिन्तयामि अनन्तरं धोनी मध्ये आगतः भवतु इदानीं किं करोति सः एवम् उपदिशति पश्यतु इदानीं किं भवति ओ एतत् पीत्वैव सीक्रेट् आफ् मै एनर्जी इति सः वदति किल एवम् एतत् पीत्वा सः एवं सेञ्चुरी ताडयति वा इति अस्माकं काचन रुचिः जायते अवगतं वा अतः एवं रीत्या स्तुतिः अर्थवादवाक्येन उच्यते इति चिन्तयामः तदेव अत्र उच्यते अर्थवादौ विचार्यते अर्थवादानां तु स्वार्थपरत्वे नाम अर्थवादवाक्येन यदुच्यते तत्र तात्पर्यं नास्ति स्वार्थपरत्वे प्रयोजनाभावात् इत्युक्ते कदाचित् वायुः क्षिप्रगामी देवता सर्वम् अस्माभिः ज्ञायते तदेव उच्यते कदाचित् बाधितः अर्थः अपि उच्यते बाधितः अर्थः तत् न सम्भवति इति वयं जानीमः किन्तु अर्थवादे एवं ग्रावाणः प्लवन्ते ग्रावाणः नाम पाषाणाः स्टोन्स् प्लवन्ते फ्लोट् जलस्य उपरि मेदकर्द् उच्यते खलु ग्रावाणः प्लवन्ते इत्यपि भवति प्लवन्ते वा न प्लवन्ते कस्यचित् कश्चन सेतुं निर्माति चेत् तस्य प्रभावात् प्लवन्ते यत्र कुत्रचित् सर्वत्र न प्लवते खलु ग्रावाणः न प्लवन्ते अतः तत्र प्रयोजनं नास्ति इति वदामि किन्तु तत् तात्पर्यं नास्ति वाक्यस्य प्रयोजनाभावात् नाम तात्पर्याभावात् इति वा वक्तुं शक्यते प्रयोजनाभावात् अध्ययनविधिवशेन किन्तु अध्ययनविधिः किं वदते प्रयोजनवत् वेदाध्ययनं विधत्ते स्वाध्यायोऽध्येतव्यः इति अध्ययने प्रवृत्तिं करोति खलु कश्चन विधिः स्वाध्यायोऽध्येतव्यः इति अध्ययने कश्चन विधिः प्रवर्तयति अस्मान् तेन विधिना किमुच्यते किमर्थम् अध्ययनं विधीयते अर्थज्ञानार्थम् अर्थज्ञानार्थं खलु अध्ययनं विधीयते कीदृश अर्थज्ञानार्थं प्रयोजनवदर्थज्ञानार्थं निष्प्रयोजनं कञ्चन अर्थं ज्ञात्वा अस्माभिः किमपि साधयितुं शक्यते वा प्रयोजनवान् कश्चन अर्थः अस्माभिः अवगन्तव्यः इत्येतदर्थम् अध्ययनविधिः अध्ययनं विधत्ते अवगतं वा किन्तु स्वाध्याये एतादृशानि अपि कानिचन वाक्यानि वर्तन्ते यस्य बाधितः अर्थः भवति अथवा यस्य च अंशस्य ज्ञानेन अर्थज्ञानेन किञ्चिदपि प्रयोजनं नास्ति यथा वायुः वेगेन गच्छति इति अंशस्य ज्ञानेन प्रयोजनं किमपि नास्ति ग्रावाणः प्लवन्ते इत्यत्र बाधितः एव कश्चन अर्थः किन्तु प्रयोजनवान् अर्थः न ज्ञायते किन्तु प्रयोजनवान् कश्चन अर्थः ज्ञातव्यः इति केन अवगम्यते स्वाध्यायः अध्येतव्यः इति विधिना अवगम्यते சரியா போச்சு அப்பா அவனுக்கு புரிஞ்சுதா புரியுற மாதிரி இருக்கு தமிழில் சொன்னால் மட்டும் புரிஞ்சிருமா இதெல்லாம் சம்ஸ்கிருதத்தை ஃபாலோ பண்ணணும் அதாவது சுவாத்தியாயோத்தியேதவியங்கிற அத்தியன விதி சப்பிரயோஜனமான அர்த்த ஞானத்துக்காக அத்தியனத்தை விதிக்கிறது அப்போ சுவாத்தியாய விதியினால் விதிக்கப்பட்ட அத்தியனத்துக்கு பிரயோஜனவத் அர்த்தஜானம் ஃபலம் நிஷ்பிரயோஜனமான அர்த்தஜானம் வந்தால் பிரயோஜனம் ஒன்றும் இல்லை வாயு வேகேன கச்சத்தின்னு ஒரு விதி ஒரு வேத பாகத்தில் சுவாத்தியாயத்தில் இருக்கிற ஒரு அம்சம் அர்த்தவாத வாக்கியம் போதயதி வாயு வேகேன இதுக்கு வேதம் சொல்லிக் கொடுக்கணும் நமக்கு கேட்பான் இல்லை கிராவான ஃப்ளவந்தே தப்பாக அர்த்தம் இருக்குது அது மாதிரி கேட்பான் இல்லையா அப்போ பிரயோஜனவத்தான அர்த்தத்தை தெரிஞ்சுக்கணும்னு சுவாத்தியாய விதி விதிக்கிறது அத்தியனத்தை பிரயோஜனமான அர்த்த ஞானத்துக்காக ஆனால் அந்த சுவாத்தியாயத்தில் இந்த மாதிரிலாம் இருக்குது அப்போ என்ன பண்ணணும்னு கேட்டால் இந்த அர்த்தவாத வாக்கியத்துக்கும் பிரயோஜனம் இருக்குதுன்னு சொல்லணும் ஆனால் அந்த வாக்கியத்தினுடைய டைரக்ட் மீனிங் இருக்கே एतदर्थं किं वक्तव्यम् अर्थवादवाक्यानामपि प्रयोजनम् अस्ति इति वक्तव्यं किन्तु यथाश्रुतार्थः भवति किल अर्थवादवाक्यस्य तेन अर्थेन किञ्चित् प्रयोजनं नास्ति किन्तु
लक्षणया अर्थवादवाक्येन किम् उच्यते यद् विधीयते तस्य स्तुतिः क्रियते अवगतं वा இப்போ வாயு வேகேன போகிறது வேகேன கச்சதி इति तात्पर्यं न किन्तु तद्वशात् यागः इत्युक्तौ वेगगमनशीला देवता अस्य यागस्य भवति किल अतः अयं यागः उत्कृष्टः प्रशस्तः வேகமாக போகக்கூடிய தேவதை இந்த யாகத்துக்கு இருக்கு இல்லையா அதனால் அந்த தேவதையை கொண்ட இந்த யாகம் உயர்ந்தது அப்படின்னு உயர்வு அந்த பிராசஸ்திய புத்தி ஜாயते चेत् प्रवृत्तिः झटिति जायते आलस्यादि प्रतिबन्धकं यदस्ति तं प्रतिबन्धं निवर्तयति अर्थवादवाक्यम् अतः प्राशस्त्यलक्षणया प्रयोजनवत्वम् अस्ति अर्थवादवाक्यस्य इति अत्र सिद्धान्तः क्रियते प्रयोजनाभावात् स्वार्थपरत्वे प्रयोजनाभावात् अध्ययनविधिवशेन फलवदर्थज्ञानार्थत्वस्य आवश्यकत्वात् विधेयगतप्राशस्त्यप्रतिपादनद्वारा विधिवाक्यैकवाक्यतया प्रामाण्यं सरिया विधेयगतप्राशस्त्यप्रतिपादनद्वारा विधेयं न यद्विधीयते तद्विधेयं तद्गतं यत् प्राशस्त्यं तत् प्रतिपादयति अर्थवादवाक्यम् इति एवम् अर्थवादवाक्यस्य प्रयोजनं भवति विध्येकवाक्यतया प्रामाण्यमपि वर्तते स चतुर्विधः निन्दा प्रशंसा परकृति पुराकल्पभेदात् निन्दार्थवादः प्रशंसार्थवादः परकृतिरूपः अर्थवादः मया पूर्वं पाठितं वा इदं नास्ति किल परकृतिः पुराकल्पः इति चतुर्विधः अर्थवादः वर्तते तत्र निन्दार्थवादो यथा निन्दार्थवादः तस्य उदाहरणं दीयते असत्रं वा एतद्यदछन्दोमम् अश्रुजं हि रजतं यो बर्हिषि ददाति पुरास्य संवत्सरात् गृहे रुदन्ति इत्यादि निन्दार्थवादः नाम इदानीं पश्यतु एकम् उदाहरणम् असत्रं वा एतं सत्रयागे छन्दोमम् इति कश्चन सामविशेषः विधीयते तद्विधेः पार्श्वे अर्थवादवाक्यम् असत्रं वा एतत् यद् अछन्दोमं यत्र छन्दोमसाम न वर्तते तद् सत्रं वा तद् असत्रम् इति निन्दा क्रियते तेन अन्यस्मिन् सत्रयागे यत्र छन्दोमसाम नास्ति सः सत्रयागे एव नास्ति इति उच्यते वा न छन्दोमसाम उत्कृष्टम् इत्येव तात्पर्यम् अवगतं वा न पुरिल असत्रं वा एतत् यद् छन्दोमसाम इल्लाத யாகம் அது இல்லாத சத்திர யாகம் அதெல்லாம் ஒரு சத்திர யாகமானு நிந்த பண்ணுறான் அப்படின்னு ஒரு சாமம் இருக்குது அந்த சாமத்தை உனக்கு தெரியுமே சந்தோம சாமன்னா என்னப்பா தெரியலையா சரி சந்தோமம்னு ஏதோ ஸ்தோத்திரமோ சாமம் ஏதோ இருக்குது அது இல்லாத அது வந்து ஒரு சத்திர யாகத்தில் விதிக்கிறது விதிச்சுட்டு அது பக்கத்தில் ஒரு அர்த்தவாத வாக்கியம் சந்தோம சாம இல்லாத ஒரு யாகம்லாம் யாகமா அப்போது வந்து மிச்ச யாகம்லாம் வேஸ்ட்டா அப்படி இல்லை இந்த யாகம் அந்த சந்தோம சாம கொண்டதாக இருக்குது அதனால் உயர்ந்தது அதுதான் தாத்பரியம் மேட்ச்சு பார்க்கும்பொழுது பேட்ஸ்மேன்னா கோலி தான்டையா கோலி தான்ப்பா அப்படின்னா அப்போ வந்து யார் டிராவிட்லாம் வந்து என்ன விக்கெட் கீப்பரா லக்ஷ்மண்லாம் ஃபுட்பால் பிளேயரா சும்மா ஆனால் அந்த நேரத்தில் மேட்ச் பார்க்கும்போது கோலியோடைய உயர்வை நீ பேசுகிற சரியா बैट्स्मैन् इत्युक्तौ बौलर् इत्युक्तौ बुम्रा एव इति वदति तर्हि शमी वा कश्चन यः भवति बौलिङ्ग् करोति सः किं बैट्स्मैन् वा गिल्ली कबड्डी प्लेयर् वा नास्ति किल सः अपि बौलर् एव किन्तु तदानीं तस्य उत्कर्षबुद्धिः आनीयते भवता अन्यः कश्चन धोनी एव बौलिङ्ग् कर्तुम् आगच्छति चेदपि रैट् हैण्ड् बौलर् इति प्रदर्शयन्ति यः बौलिङ्ग् करोति सः बौलर् तावदेव तद्वत् यागः देवतोद्देशेन द्रव्यत्यागः अस्ति चेत् यागः सत्रयागश्चेत् तस्य लक्षणमस्ति चेत् सत्रयागः छन्दोम नास्ति इति कृत्वा असत्रं तथा न तात्पर्यम् अवगतं वा एवं रीत्या निन्दार्थवादः अन्यस्य निन्दया विधेयस्य प्राशस्त्यं क्रियते अन्य यद्विधीयते तस्य अन्यत् निन्द्यते
अन्यस्य निन्दायां न तात्पर्यं स एव कोहली औट् जातः चेत् अग्रिम ब्याट्स्मेन् एव भवान् उत्कृष्टः दैवम् इति चिन्तयति अवगतं वा जडेजा वा कश्चन 50 वा मिनिमम् तेन ताडनीयं खलु अक्षर् पटेल् वा केनचित् अतः बैटिंग करणकाले सस्य स्तुतिः क्रियते भवता तावदेव अन्यस्य निन्दा न तात्पर्यं निन्दायां न तात्पर्यं किन्तु तस्य स्तुतौ तात्पर्यम् अवगतं वा न हि निन्दा निन्द्यं निन्दितुं प्रवृत्ता अपि तु स्तुत्यं स्तोतुम् इति अस्ति एवमस्ति अश्रुजं हि रजतं यो बर्हिषि ददाति पुरास्य संवत्सरात् गृहे रुदन्ति अत्र एकं वाक्यमस्ति देवासुराः संयत्ता आसन् ते देवा विजयमुपयन्तः इति आरभ्य अग्नौ वामं वसु सन्यदधत इति अस्ति देवासुरयुद्धं प्रवृत्तं अदिल्ल रक्षोहनवलगहन अदिल्ल देवासुरयुद्धकाले ऐश्वर्यं सर्वं नश्यति किल अतः वामं वसु किञ्चित् धनम् अग्नेः निकटे दत्तवन्तः देवाः सर्वे इदं किञ्चित् भवान् रक्षतु युद्धसमाप्त्यनन्तरं युद्धे जयः वा पराजयः वा न निश्चितः पराजयश्चेदपि स्वीकर्तुं शक्यते जयश्चेदपि पुनः तद्धनं स्वीकृत्य उपयोक्तुं शक्यते किल अग्निः तद्धनं स्वीकृत्य पुनः जयं प्राप्तवन्तः मया अस्माभिः दत्तं किल धनं तत् कुत्र इति न ददामि इति अग्निः उक्तवान् अन्ये देवाः अग्निं ताडितवन्तः ताडनं स्वीकृत्य रोदनं कृतवान् अग्निः तद् रोदनेन रजतम् उत्पन्नम् अतः यागे रजतदानं न कर्तव्यं यः यागे रजतं ददाति पुरास्य संवत्सरात् गृहे रुदन्ति संवत्सरात् पूर्वं तस्य गृहे रोदनं भवति इति एकः अर्थवादः अवगतं वा इदानीं कश्चन यागे स्वर्ण इत्यादि दक्षिणा स्वर्णं वा गौः वा इत्यादि दानमस्ति यागे विहितं किन्तु तस्य स्थाने कश्चन रजतं ददाति मम गृहे रोदनं भवति वा पश्यामः तत्र तात्पर्यं न इत्युक्ते यस्य रोदनम् अपेक्षितं तेन रजतदानं कर्तव्यम् इति न वेदः बोधयति रजतदानं निषिद्धं तावदेव रजतदानं यागे न कर्तव्यम् इत्येव वेदस्य विधौ तात्पर्यम् अवगतं वा पुरिञ्जिदा सरि अतः एवमस्ति दानं रजतदानं निषिध्यते यागार्थम् अद सैलेण्ट् पण्ड्रे प्रिन्सिपल् सर इदु पास् पण्ड् तथा च एवं निन्दार्थवादः अयं निन्दार्थवादस्य अश्रुजं हि रजतं यो बर्हिषि बर्हिर्नाम यागः ददाति पुरास्य संवत्सरात् गृहे रुदन्ति इत्यादि अनन्तरं निहोता सत्स्य बर्हिषि बर्हिः शब्दस्य यागः इत्यर्थः अनन्तरं दर्भविशेषः बर्हिः इति दर्भाणामपि नाम अस्ति मयूरस्य पिच्छमस्ति किल तदपि बर्हिः इति उच्यते अवगतं वा बर्हिः बर्हिषि बर्हिंषि भवतु बर्हापीठं बर्हापीडं नटवरवं बर्हिर्मुखः क्रतुभुजः गीर्वाण अग्नेः नाम न बर्हिर्मुखाः देवानां नाम बर्हिर्मुखाः नाम यागमुखाः यागे उत्सुकाः बर्हिः भवतु बर्हिः बहवः अर्थाः सन्ति बर्हिः शब्दस्य भवतु प्रशंसार्थवादो यथा शोभतेस्य मुखं य एवं वेद यः एवं वेद कश्चन वेदभागः भवति किञ्चित् कस्यचित् यागस्य विधिवाक्यानि एवं प्रकरणं समाप्यते यः एवं वेद यः एवम् इदं जानाति तस्य मुखं शोभते इति अस्ति एवं तद्वेदभागं पठित्वा वस्तुतः शोभा भवति वा न वा अन्य विषयः किन्तु तद् यागः ज्ञात्वा अनुष्ठातव्यः इत्यत्र तात्पर्यं वायुर्वेक्षेपिष्टा देवता मया अत्र अस्य अर्थवर्णनं कृतं वायुमेव स्वेन भागधेयेनोपधावति स एवैनं भूतिङ्गमैति इत्यादिः प्रशंसार्थवादस्य उदाहरणम् अनन्तरं
परकृतिः परेण महता पुरुषेण इदं कर्म कृतम् इति प्रतिपादकः अर्थवादः परकृतिः महता पुरुषेण अन्येन कृतम् इति मया उक्तं किल तेण्डुल्कर् सामान्यतः स्पोर्ट्स् उत्सुकानां सः महान् वर्तते सः पिबति बूस्ट् इति उच्यते चेत् परेण पुरुषेण इदं क्रियते अतः मयापि कर्तव्यम् इति वेदेपि एवमस्ति अग्निर्वा अकामयत अन्नादो देव एवमस्ति खलु अग्निः अहम् अन्नाद् देवानाम् अन्नादः भवामि इति अकामयत तस्य इच्छा आगता सः कृत्तिकाभ्यः इष्टिं कृतवान् अग्निः वस्तुतः अग्निः करोति वा इष्टिं करोति वा अग्निः देवता खलु सः कथं यागं करोति इत्यादि चिन्तयितुं शक्यते अस्माभिः किन्तु तत्र तात्पर्यं नास्ति अग्निरेव एनं यागम् अनुष्ठितवान् चेत् अस्माभिरपि अयं यागः एवम् अनुष्ठाय अन्नादः जातः चेत् अस्माभिरपि अनुष्ठाय तस्य यागस्य फलं प्राप्तव्यम् इत्येव तस्य तात्पर्यं सः वस्तुतः कृतवान् वा न वा अन्यो विषयः तद् लोरियल् इति शाम्पू ऐश्वर्या राय् उपयुङ्क्ते वा न वा अन्यो विषयः शाम्पू वा किमपि मुखे लेपनं वा सा उपयुङ्क्ते वा न वा सा तु सामान्यतः चूर्णम् आयुर्वेदचूर्णं किमपि स्वीकृत्य न जानीमः कदाचित् उपयुज्यते न ज्ञायते किन्तु सा एव तद् उपयुङ्क्ते चेत् मयापि उपयोक्तव्यम् इति अन्याः स्त्रियः तद् स्वीकुर्वन्ति क्रयणं कुर्वन्ति अतः क्रयणे प्रवृत्तिः सम्पादनीया तावदेव तस्य तात्पर्यं तद्वत् यागे प्रवृत्तिः वेदेन सम्पादनीया अस्माकं परेण महता पुरुषेण इदं कर्म कृतम् इति प्रतिपादकः अर्थवादः परकृतिः यथा अग्निर्वाकामयत अवगतं वा परप्रवक्तृकार्थप्रतिपादकः अर्थवादः पुराकल्पः यथा तमशपत् धिया धिया त्वावध्यासुः तम अशपत् परप्रवक्तृकः एवं सः उक्तवान् उपदिष्टवान् एवं रीत्या तम अशपत् इति अस्ति धिया धिया त्वावध्यासुः इत्यादि स्पष्टतया अर्थः न ज्ञायते भवतु तत्र निन्दार्थवादः कथं कार्यं करोति इति वदति विधेय अन्यनिन्दा द्वारा विधेयस्य प्राशस्त्यं गमयति एकस्मिन् स्क्रीन् मध्ये साधारण सोप् इति एकं भवति तत्र बहवः क्रिमिकीटाः भ्रमन्ति डेटाल् इति अन्यत्र सिन्ताल् वैट् किमपि एवम् अत्र अस्मिन् पार्श्वे दृश्यते तत्र क्रिमिद्वयमेव किमपि अस्ति एवं भवति किल विधेयं लैज़ाल् वा किमपि डेटाल् इति चिन्तयतु विधेय अन्यनिन्दाद्वारा विधेयान्यत् यत् तस्य निन्दां कृत्वा विधेयस्य स्तुतिः क्रियते एवं किल तदेव अत्र उच्यते विधेय अन्यनिन्दाद्वारा विधेयप्राशस्त्यपरत्वम् अत्र अस्माकम् उदाहरणे कथं पश्यतु अश्रुजम् इत्यादि रजतनिन्दाद्वारा रजतदाननिषेधः अत्र विधीयते किं विधीयते रजतदाननिषेधः विधीयते नाम अज्ञातः ज्ञाप्यते निषेधः विधीयते कथम् इति न प्रष्टव्यं रजतदाननिषेधः नूतनतया ज्ञायते तर्हि इत्यादि रजतं निन्द्यते विरोधाभावात् इतरेषां त्रयाणां साक्षात् प्राशस्त्यपरत्वमेव निन्दार्थवादं त्यक्त्वा प्रशंसा परकृतिः पुराकल्पः इत्यादिः किं करोति साक्षात् स्तुतिं करोति वायुर्वै इत्यर्थवादस्य वायुः क्षिप्रगामित्वात् अतीव प्रशस्ता देवता अतः तद्दैवत्यं कर्म प्रशस्तं वायुः क्षिप्रगामी शीघ्रगामिनी देवता अतः अतीव उत्कृष्टा तद्दैवत्यं कर्म अवश्यं कर्तव्यम् इति विधेयकत्वम् अवगतं वा अग्निर्वा कामयत इत्यस्य अग्निदैवत्यः यागः पूर्वकाले अग्निना कृतत्वात् प्रशस्तः आधिक्यात् इदानीम् अन्यैः यजमानैः अवश्यं कर्तव्यः इति विधेयकर्मगतप्राशस्त्यद्वारा विधेयकवाक्यत्वम् एवम् अन्यत्रापि ऊह्यम् अन्यत्रापि एवमेव ऊहितुं शक्यते क्वचित् कार्यान्तरमपि अस्ति अर्थवादस्य प्राशस्त्यप्रतिपादनमेव कार्यमिति न क्वचित् अन्यकार्यनिमित्तमपि अर्थवादानाम् उपयोगः अस्ति कथम् अक्ताः शर्कराः उपदधाति अक्ताः नाम द्रवेण अनुलिप्ताः इत्यर्थः नेनैकपट्ट शर्करा शब्दस्य पाषाणविशेषः अर्थः कूयाङ्गल् इति उच्यते तमिळ्भाषायां पेबल् इति आङ्ग्लभाषायाम् उच्यते शर्करा शब्देन अत्र उच्यते अवगतं वा
अक्ताः शर्कराः नाम अञ्जनं नाम द्रवद्रव्येन लेपनं तदेव खलु अञ्जनं अञ्जनं न मेल पूसरद् तस्यापि मयि इत्यस्यापि अञ्जनमिति अत एव नाम किञ्चित् द्रवद्रव्येन लेपनं तदेव खलु अञ्जनम् अक्ताः शर्कराः नाम यस्य लेपनं जातं तादृशशर्कराः स्थापनीयाः होमकुण्डे वा कुत्रचित् चयनसन्दर्भे इदं विधिवाक्यं केन अक्ताः इति प्रश्नः जलेन वा द्रवद्रव्यं बहु अस्ति लोके केन अञ्जनं कर्तव्यम् इति शङ्का भवति किल पार्श्वे तेजो वै घृतम् इति अस्ति विधिवाक्ये घृतेन अक्ताः इति नास्ति किन्तु पार्श्वे घृतस्य स्तुतिः दृश्यते तेन कः निर्णयः जायते यद् अक्ताः इति अस्ति तत् घृतेन अक्ताः इति निर्णयार्थमपि प्रशंसार्थमेव न स्पष्टतार्थं विधिवाक्यस्य निर्णयः यत्र न जातः तत्र स्पष्टता आधायकतयापि निर्णयार्थमपि अर्थवादवाक्यस्य उपयोगो वर्तते अक्ताः शर्करा उपदधाति इति विधौ अक्ताः इति पदेन द्रवद्रव्यसामान्यं प्रतीयते तच्च द्रव्यं किम् इति सन्देहे तेजो वै घृतम् इत्यर्थवादात् घृतम् इति निश्चीयते इति तेजो वै घृतम् इति अर्थवादस्य सन्दिग्धार्थनिर्णायकत्वेन प्रामाण्यं सन्दिग्धार्थनिर्णायकत्वमपि अस्ति इति अर्थवादप्रकरणं समाप्यते अनन्तरं मन्त्रप्रकरणम् आरभ्यते तत् श्वः पठामः सूर्यनारायणं वन्दे देवीं त्रिपुरसुन्दरीं गुरूणधिगतार्थांश्च निरन्तरमहं भजे